ॐ ह्रीं श्रीं क्लीं ऐं अरं बं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां धीं धीं द्रावद्व नमोर्ते भगवते श्रीमती पवित्रविशेषयामिति स्वाहा स्वाहा। तीर्थोत्तरेभिकान्तान् जय। क्रोधकैरविनयामि महाभिषेकम्। ॐ ह्रीं श्री विश्वदेवीरान्तां सुगन्धजलाभिषेकं करोमीति स्वाहा। ॐ ह्रीं श्री विश्वदेवीरान्तां सुगन्धजलाभिषेकम् इक्षुरसाभिषेकं करोमीति स्वाहा। ॐ ह्रीं श्री विश्वादिवीरान्तान् इक्षुरसाभिषेकं करोमीति स्वाहा। ॐ ह्रीं श्री विश्वादिवीरान्तान् पादं दुग्धाभिषेकं करोमि विश्वादिवीरान्तान् सन्त्रारसाभिषेकं करोमीति स्वाहा। ॐ ह्रीं श्री विश्वादिवीरान्तान् सन्त्रारसाभिषेकम्। ॐ ह्रीं श्री विश्वादिवीरान्तान् सर्वौषधाभिषेकं करोमीति स्वाहा। विश्वादिवीरान्तान् नारियलरसाभिषेकं करोमीति स्वाहा। ॐ ह्रीं श्री विश्वादिवीरान्तान् नारियलरसाभिषेकं करोमीति स्वाहा। श्रीमन्तं भगवन्तं कृपासन्तं विश्वादि महावीर पर्यन्तं चतुर्वेशतीर्थङ्करं परं देवमादयनमादयमुदिव्यवरचिते खण्डे भारते उत्तरप्रदेश मिथिलापुरी दिगम्बर जयन्ती क्षेत्रे भीम निर्माण संवत 2552 मासे वैशाख मासे कृष्ण पक्ष तृतीयं सोमवारवासे रविवारवासे मुनियार का श्रावक श्राविका चतुर्थ कलश अभिषेकं करोमिति विश्वादि वीरान्तान् पुष्पं वृष्टिं करोमि स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् पुष्पं वृष्टिं नमः सिद्धेभ्यः। श्री वीतरागाय नमः। श्री वीतरागाय नमः। श्री वीतरागाय नमः। ॐ ह्रीं नमोरते भगवते श्रीमते पार्श्वतीर्थंकराय द्वादश चक्र परिवर्धनाय अनंत ज्ञानाय अनंत दर्शनाय अनंत वीराय अनंत सुखाय सिद्धाय बुद्धाय त्रिलोक वंशकराय सत्य ज्ञान उपसर्ग विनाशनाय घाति कर्म नाशनाय अघाति कर्म नाशनाय अपवादम।